श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम्। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तम उपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानीश्वरः। पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। यः एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। इति श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।